नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डं 37 सर्गः। अप्रियपत्यवचनं तच्छ्रुत्वा राक्षसेन्द्रस्य वाक्यं वाक्यविशारदः प्रत्युवाच महाप्राज्ञः मारीचो राक्षसेश्वरं सुलभा पुरुषा राजन् सततं प्रियवादिनः अप्रियस्य च पत्यस्य भक्ता श्रोता च दुर्लभः ननूनं बुध्यसे रामं महावीर्यं गुणोन्नतम् अयुक्तचारच्चपलः महेन्द्रवर्णोपमम् अपि स्वस्ति भवेत्ताद सर्वेषां भुवि रक्षसाम् अपि रामो न संक्रुद्धः कुर्याल्लोकमराक्षसम् अपि ते जीवितान्ताय नोत्पन्ना जनकात्मजा अपि सीता निमित्तं च न भवेद्व्यसनं महत् अपि त्वामीश्वरं प्राप्य कामवृत्तं निरङ्कुशम् न विनश्येत् पुरी लङ्का त्वया सहस राक्षसां त्वद्विदः कामवृत्तो हि दुःशीलः पापमन्त्रितः आत्मानं स्वजनं राष्ट्रं स राजा हन्ति दुर्मतिः न च पित्रा परित्यक्तः नामर्याद कथञ्चन न लुब्धो न च दुःशीलः न च क्षत्रियपांसनः न च धर्मगुणैर्हीनः कौसल्यानन्दवर्धनः न तीक्ष्णो न च भूतानां सर्वेषामहिते रतः वञ्चितं पितरं दृष्ट्वा कैकेय्या सत्यवादिनं करिष्यामीति धर्मात्मा तादप्रव्रजितो वनं कैकेय्या प्रियकामार्थं पितुर्दशरथस्य च हित्वा राज्यं च भोगां च प्रविष्टो दण्डकावनं न रामकर्कशस्ताद न विद्वान् न जितेन्द्रियः अनृतं दुश्रुतं चैव नैव त्वं वक्तुमर्हसि रामो विग्रहवान् धर्मः साधु सत्यपराक्रमः राजा सर्वस्य लोकस्य देवानामगवानिव कथं त्वं तस्य वैदेहीं रक्षितां स्वेन तेजसा इच्छसि प्रसभं हर्तुं प्रभामिव विवस्वतः शरार्षिशमनादृश्यं चापखड्गेन्दनं रणे रामाग्निं सहसा दीप्तं न प्रवेष्टुं त्वमर्हसि धनुर्व्याधिदीप्यास्यं शरार्षिशममर्षणं चापपाशधरं वीरं शत्रुसैन्यप्रहारिणं राज्यं सुखं च संत्यज्य जीवितं चेष्टमात्मनः नात्यासादयितुं ताद रामान्तकमिहार्हसि अप्रमेयं हि तत्तेजः यस्य सा जनकात्मजा न त्वं समर्थस्तां हर्तुं रामचापाश्रयां वने तस्या सा नरसिंहस्य सिंहोरस्कस्य भामिनी प्राणेभ्योऽपि प्रियतरा भार्या नित्यमनुव्रता न सा दर्शयितुं शक्या मैथिल्योजस्विन प्रिया दीप्तस्येव हुताशस्य शिखा सीता सुमध्यमा किमुद्यमम् इमं व्यर्थं कृत्वा ते राक्षसादिव दृष्टश्चेत्त्वं रणे तेन तदन्तं तव जीवितं च सुखं चैव राज्यं चैव सुदुर्लभं यदिच्छसि चिरं भोक्तुं मा कृता रामविप्रियं स सर्वैः सचिवैः सार्धं विभीषणपुरोगमैः मन्त्रयित्वा तु धर्मिष्ठैः कृत्वा निश्चयमात्मनः दोषाणां च गुणानां च सम्प्रदार्य बलाबलम् आत्मनश्च बलं ज्ञात्वा राघवस्य च तत्त्वतः हिताहितं विनिश्चित्य क्षमं त्वं कर्तुमर्हसि अहं तु मन्ये तव न क्षमं रणे समागमं कोसलराजसूनुना
इदं हि भूय शृणु वाक्यमुत्तमं क्षमं च युक्तं च निशाचरेश्वर। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे अप्रियपत्यवचनं नाम 37 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।